हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्ष्यायाः 42तमं दिनम्। अस्तु, इदानीम् अग्रिमं सूत्रं पठामः। तत्र षष्ठोटि इति सूत्रं, पदत्रयं शः छः अटि, पुनः झयो हो अन्यतरस्यां, तस्मात् पुनः झयः अन्यतरस्याम्, एतत् पदद्वयमपि तत्र अनुवर्तते। पुनः पूर्वत्र सिद्धम् इति अधिकारः प्रवर्तते, पुनः संहितायाम् इत्यपि अधिकारः तत्र प्रवर्तते। एतत् विधिसूत्रं। पदार्थं पश्यामः। झयः इत्यनेन झै वर्णात् परम्, अत्र पुनः पञ्चमी अस्ति, अतः झै वर्णात् परम् इति पूर्वनिमित्तं तत्र सूच्यते। अतः वर्गप्रथमः, द्वितीयः, तृतीयः, चतुर्थः तत्र गृह्यन्ते। पुनः तत्र शकारः षष्ठी एकवचनान्तं रूपम् इति कारणेन शकारस्य स्थाने इति स्वीक्रियते। पुनः छः इत्यत्र चकारः भवति, इत्युक्ते चकारः छः इति प्रथम एकवचनान्तं रूपं, तेन आदेशः इति ज्ञायते। अतः शकारस्य स्थाने चकारः भवति। अटि, अट् वर्णे परे, अत्र अट् इति परनिमित्तं भवति। अट् इत्यनेन अच् वर्णाः सर्वे अपि अच् स्वराः सर्वे अपि गृह्यन्ते। तथा हायवरट्, तथा हायवर, एते चत्वारः अपि तत्र गृह्यन्ते। अन्यतरस्यां पुनः एतदपि विकल्पेन एव भवति। कः अर्थः? यत्र शकारात् पूर्वं झै वर्णः तथा शकारात् परम् अट् वर्णः यत्र भवति, तत्र शकारस्य स्थाने छकारः विकल्पेन भवति इति अर्थः। अस्तु, इदानीं एतत् सर्वमपि संहितायामेव भवति इति ज्ञेयम्। अत्र एतादृशं दृश्यते, झै वर्णः शकारः अट् वर्णः, यत्र एतादृशं दृश्यते तत्र शकारस्य स्थाने छकारः भवति। इदानीम् अत्र झै वर्णं स्वीकुर्मश्चेत्, झै वर्णे यद्यपि वर्गप्रथमाः, द्वितीयाः, तृतीयाः, चतुर्थाः गृह्यन्ते, तथापि तत्र शकारः संहितायाम् अस्ति इति कारणेन तत्र सर्वदा चर्त्वं भवति एव। यदि चर्त्वं भवति तर्हि वर्गप्रथमः एव अवशिष्यते तत्र वस्तुतः। यथा तत्र पूर्वस्मिन् सूत्रे वर्गतृतीयः एव भवति इति अस्माभिः दृष्टं, तद्वत् अत्र अस्मिन् सूत्रे शकारः परवर्णः अस्ति इति कारणेन झै वर्णेषु वर्गप्रथमः एव अन्ते भवति, चर्त्वे कृते परे। अतः वर्गप्रथमः, द्वितीयः, तृतीयः, चतुर्थः इत्यपि तत्र झै वर्णेन गृह्यते, तथापि वर्गप्रथमः एव तत्र वस्तुतः भवितुम् अर्हति। अतः वर्गप्रथमः कश्चन वर्णः, ततः परं शकारः, ततः परम् अट् वर्णः। अट् वर्णो नाम अच् स्वराः, सर्वे स्वराः, तथा हकारः, यकारः, वकारः, रकारः अथवा रेपः। यदि एतादृशं भवति तत्र शकारस्य स्थाने चकारः भवति। इदानीं प्रायशः सः प्रश्नः उत्तरितः इति मन्ये। पूर्वत्र किमर्थं झै इति कृतं, झष् इत्येव भवेत् खलु इति पृच्छामः चेत्, तत्र झै शब्दस्य अनुवर्तनम् अस्मिन् सूत्रे आवश्यकम् अस्ति इति कारणेन अत्र अस्मिन् सूत्रे झै वर्णः, अत्र झै इत्यनेनैव तत्र प्रथमवर्गस्य वर्णस्य अपि ग्रहणं भवति। अतः उभयत्र अपि कार्यं भवति इति कारणेन तत्र झै इति स्वीकृतम्। अस्तु, इदानीं उदाहरणानि वयं पश्यामः। अत्र लघु सरलं सूत्रमेव एतत्। अत्र किम् इति उच्यते, तद् शिवः इति उदाहरणं। तत्र तद् इत्यत्र पदत्वं वर्तते, तेन पदान्तजष्त्वं भवति, तेन तद् शिवः इति रूपं। पुनः श्चुत्वं भवति, तेन दकारस्य जकारादेशः भवति। किमर्थं? तत्र शकारः अस्ति, अतः श्चुत्वं भवति। श्चोः श्चुनाश्चुः इति, स्तोः श्चुनाश्चुः इति। पुनः जकारः भवति, पुनः चर्त्वं भवति, चकारस्य स्थाने चकारादेशः भवति। किमर्थं? शकारात् परे, शकारे परे इत्युक्ते शकारे परे चर्त्वं भवति, चकारः। अत्र संहिता अस्ति कारणेन अवश्यं तत्र विकल्पेन चर्त्वं न भवति। तच् शिवः इति रूपं।
पुनः चत्वम् अत्र षष्ठोटि इत्यनेन चत्वं विकल्पेन भवति शकारस्य। किमर्थम्? अत्र पूर्वं वर्गप्रथमः, ततः परं शकारः, ततः परम् अट् वर्णः। अत्र शकारात् परम् इकारः अस्ति, शिवः इत्यत्र शकारात् परम् इकारः, सः इकारः अट् वर्णः। अतः वर्गप्रथमः शकारः अट् वर्णः, अतः शकारस्य स्थाने चकारः, अतः तच् शिवः इति रूपम्। अत्र चत्वं विकल्पेन भवति इति कारणेन रूपद्वयं तच् शिवः तच् शिवः एवं रूपद्वयं भवति। अनन्तरं द्वितीयम् उदाहरणं वाक् शुद्धिः इत्यत्रापि पदान्तजष्टुं वाग् शुद्धिः, ततः परं चर्त्वं वाक् शुद्धिः, ततः परं विकल्पेन चत्वं। कथं? वर्गप्रथमः शकारः अट् वर्णः, अत्र अट् वर्णः शुद्धि इत्यत्र उकारः हट् वर्णः, शकारात् परम् उकारः अस्ति, सः उकारः हट् वर्णः, अतः वर्गप्रथमः शकारः अट् वर्णः, अतः शकारस्य स्थाने चकारः, अतः वाक् शुद्धिः इति रूपम्। अतः विकल्पेन भवति इति कारणेन वाक् शुद्धिः वाक् शुद्धिः एवं रूपद्वयं भवति। अनन्तरं मधुलिट् शेते, तत्र पदान्तजष्टुवेन मधुलिट् मधुलिट् शेते, पुनः चर्तुवे कृते मधुलिट् शेते, पुनः अत्र पश्यामः वर्गप्रथमः टकारः प्लस् शकारः प्लस् अट् वर्णः एकारः, शेते इत्यत्र शकारात् परम् एकारः अट् वर्णः, अतः शकारस्य स्थाने चकारादेशः, अतः मधुलिट् शेते इति एकं रूपं, मधुलिट् मधुलिट् छेते इति एकम् अपरं रूपम्। एवं त्रीणि उदाहरणानि द्रष्टुं शक्नुमः। अत्र अस्माकं लघुसिद्धान्तकौमुद्याम् अत्र तच्छिवः इति एकमेव उदाहरणं तत्र दृश्यते, परन्तु अन्यानि उदाहरणानि अपि ज्ञास्यामः। अस्तु, इदानीम् अत्र कश्चन विषयः, अत्र षष्ठोटि इत्यत्र एकं वार्तिकं वर्तते। एकवारं तद्वार्तिकम् एकवारं पठामः। अत्र किम् इति एतदेव वार्तिकं, छत्वममिति वाच्यम् इति वार्तिकम्। अत्र चत्वम् अमि चत्वं भवति, तन्नाम चत्वं भवति, कुत्र भवति? अमि परे चत्वं भवति इति वक्तव्यं, परन्तु अत्र अठि परे भवति इति सूत्रे उक्तम् अस्ति इति अत्र वार्तिकस्य अर्थः। सूत्रे किम् अस्ति? षष्ठोटि, अत्र अठि इत्येव अस्ति, अटि वर्णे परे छत्वं भवति इति उक्तं सूत्रे, परन्तु वार्तिककारेण किम् उच्यते? अटि परे एव न, अमि परे छत्वं भवति इति ज्ञेयम् इति उच्यते। अत्र किं ज्ञायते? अट् इत्यनेन स्वराः भवन्ति, अच् स्वराः, ततः परं हा ह व रट् तावत्पर्यन्तं सूत्रकारेण गृहीतम्। अत्र वार्तिककारेण अम् पर्यन्तं भवेत्, अट् पर्यन्तं मास्तु, अम् पर्यन्तं भवेत् इति उच्यते। तेन हा य व रट् लण् ञमङणनं तावत्पर्यन्तं तत्र चत्वं भवितुम् अर्हति इति वार्तिककारेण उच्यते। अत्र कः अर्थः? लकारः अपि भवेत्, अत्र अम् इत्यनेन अट् प्लस् लकारः प्लस् वर्गपञ्चमाः ञमङणन एते वर्णाः अपि तत्र गृह्यन्ते इति वार्तिककारेण उच्यते। अत्र एतादृशमेव अत्र सूत्रकारेण किञ्चित् उक्तं, ततः परं प्रयोगाः दृष्टाः वार्तिककारेण, तेन तत्र अटि इति स्वीकुर्मः चेत् तत्र अन्यत्र कुत्रचित् तत्र छत्वं न भवति इति कारणेन अम् पर्यन्तं वार्तिककारेण विस्तारः कृतः। अस्तु, इदानीं उदाहरणमेकं पश्यामः। उदाहरणम् अत्र अस्ति, तद् श्लोकः इति उदाहरणम्। अत्र पदान्तचष्टुं भवति तद् श्लोकः, पुनः शुत्वं भवति तज् श्लोकः, पुनः चर्त्वं भवति तच् श्लोकः। इदानीं पश्यामः चेत् वर्गप्रथमः शकारः, तस्मात् परम् अट् वर्णः नास्ति। वस्तुतः षष्ठोटि इति स्वीकुर्मः चेत् तत्र छत्वं नैव भवति,
परन्तु तत्र छत्वम् इष्यते, प्रयोगेषु तत् श्लोकः इति दृश्यते, अतः तत्र छत्वं भवेत् इति कारणेन अत्र लकारः अपि गृहीतव्यः। अत्र अट् इत्यनेन हायवर इत्यावत् एव तत्र भवति, तत्र लकारः न भवति, परन्तु अट् पर्यन्तं स्वीकुर्मः, क्षम्यताम्, अम् पर्यन्तं स्वीकरणीयम् इति वार्तिककारेण उच्यते। किमर्थम्? अत्र एतदेव उदाहरणम्। अत्र शकारात् परं लकारः वर्तते, तेन शकारस्य स्थाने तदानीं चकारः भवति। किमर्थं? वर्गप्रथमः शकारः प्लस् अम् वर्णः, अट् वर्णः न अम् वर्णः अस्ति, अतः छत्वं भवति, तेन रूपद्वयं तत् श्लोकः एवं रूपद्वयं भवति। अस्तु वा? इदानीं लकारस्य उदाहरणं दर्शितं, लन् इत्यावत् उदाहरणं वयं दृष्टवन्तः। किमर्थं तत्र वर्गपञ्चमाः अपि गृहीतव्याः इति पृच्छामः चेत् तत्र न्यामाङ्गाणान इत्येतेषां ग्रहणं किमर्थम् अत्र अमि इत्यत्र इति चेत् तत्र उदाहरणम् एतद् दर्श्यते। सुहृत् श्मश्रुः इत्यत्र पुनः जष्ट्वं पुनः श्चुत्वं सुहृज् श्मश्रुः प्लस् चर्त्वं सुहृच् श्मश्रुः। अत्र पश्यामः चेत् अत्रापि छत्वम् इष्यते इति कारणेन अट् प्रत्याहारः अम् यावत् तत्र विस्तारितम्, अतः सुहृच् वर्गप्रथमः चकारः प्लस् शकारः प्लस् मकारः, सः मकारः वर्गपञ्चमः, अतः अमि भवति, अतः शकारस्य छत्वं भवति, तेन सुहृच् श्मश्रुः अथवा सुहृच् श्मश्रुः एवं रूपद्वयं भवति। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।